पितुमाता न भवति पृथिव्यां पुत्रास्ते जननी बवः सन्ति सरलाः परं तेषामन्ते विरलतरलोहं तव सुतः मदीयोऽयं त्यागसमुचितमिदं नो तव शिवे कुपुत्रो जायेत क्वचिदपि माता न भवति जगन्मातर्मातस तव करणसेवा नरचिता नरादत्तं देवी द्रविणमपि भूयस्तव मया तथापि त्वं स्नेहं मयि निरुपमं यत् प्रकुरुषे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति त्यक्ता देवा विविधसेवा कुलतया मया पङ्कासीते रधिकमपनीते तु पयसि इदानीं च मातस्तभयति कृपानापि भविता निरालम्बो लम्बो दरदननिकं यामि शरणं स्वपाको जल्पाको भवति मधुपाकोपमगिरा निरातङ्को रङ्को विहरति चिरं कोटिकनकैः तवापर्णे कर्णे विशति मनुवर्णे फलमिदं जनः को जानीते जननि जपनीयं जपविदौ सीताभस्मालेपुं गरलमसनं दिग्पटधरो जटाधारी कण्ठे भुजगपतिहारी पशुपति कपाली भूतेषु भजति जगदीशैकपदवीं भवानी त्वत्पाणि ग्रहण परिपाटी फलमिदं नमोक्षस्याकाङ्क्ष भवविभवाञ्छापि च न मे न विज्ञानापेक्षा शशिमुखि सुखेच्छापि न पुनः अतस्त्वां संयाते जननि जननं यातु मम वै मृडानि रुद्राणि शिव शिव भवानीति जपतः नारारितासि विधिना विविधो चकारहि किं रुक्षचिन्तनपरेर्न कृतं वचोभिः श्यामे त्वमेव यदि किञ्चन मय्यनाथे वत्से कृपामुचिदभं वपरं तवेव आपत्सुमग्ना स्मरणं त्वदीयं करोमि दुर्गे करुणार्णवेशि नैता सतत्वं मम भावयेथा सुधा कृशार्ता जननीं स्मरन्ति जगदम्ब विचित्रमत्र किं परिपूर्णा करुणास्ति चिन्मयी अपराध परम्परा परं नयि माता समुपेक्षते सुतं मत्समः पातकी नास्ति पापानि तदसमानहि एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु एवं ज्ञात्वा महादेवी यथा योग्यं तथा कुरु यथा योग्यं तथा कुरु जगद्गुरु दुर्गा माता को स्वामी का जय श्री राधे अवपश्चातात् अवपुरस्तात् अवतोतरातात् अवदक्षिणात्तात् सर्वार्धातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वम् आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि
सर्वं जगद्गं त्वतो जायते सर्वं जगद्गं तत्तस्तिष्ठति सर्वं जगद्गं त्वयि लयमेष्यति सर्वं जगद्गं त्वयि प्रत्येति त्वं भूमिरापो नरो नीलो नमः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयाधरः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मा पूर्वस्वरं गणादीन् पूर्वमुच्चार्य गणादीन् सदनन्तरम् अनुस्वारः परतरः हरदे विलसितं तारेण रुद्धम् एतत् कर्मणोऽर्थरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तिरूपं बिन्दुरुत्तररूपं नारदः सन्धानं समिता सन्धिः सैसागरे सविद्या गणपतिः नित्यगायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं कुशलार्यं रदं च वरदं हस्ते बिभ्राणं मुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवात्सं रक्तगन्धां दीप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुतं प्रियम् आर्यभूतं च शिष्यादो प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनाम्बरः नमो प्रातपते नमो गणपते नमः प्रणपते नमस्ते लम्बोदराय एकदन्ताय वीरविनाशिने श्रीभूताय श्रीवरदमूर्तये नमः आदित्यवर्णे तपसो विजातो वनस्पतिस्तवभिक्षोरविल्वः सस्याफलानि तपसा विदन्तु मायान्तराय सवैयालक्ष्मी उभयतुमां देवसखा प्रेतिस्वमणिनाथः प्रादुर्भूतोऽस्मि वास्यस्मिन् कृष्टिमित्यं ददातु मे सिद्धिपाठमलां ज्येष्ठामलक्ष्मीन्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्वृणमेन्द्रियः गन्धद्वारान्तरागस्तां नित्यपुष्टां करेश्वरीम् ईश्वरीं सर्वभूतानां तामिहोपभवे श्रियम् मनसा काममातुरीं वाचा सत्यमसि महिका आदार्य कर्णिन्यस्तिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मावः तान्मावाजातवेदो लक्ष्मीमर्पकारिणीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वन्विदेयं पुरुषाणः सुखां पञ्चदशं श्रीकामः सततं लभे श्रीकामः सततं लभे जोरामाजस्य प्रेयस्पदक्षयनि मन्मनोद्वरितं जगद्गुं समिमं ददातु विश्वे देवास इहमादयन्तावो हरिषा ॐ हरियाय नमः ॐ मा अबोधिः समिधा जनानां प्रतिहेनुमिवायते मुखासम् युवा इव प्रवयामुचिहानाः प्रभानवः शिशतेनाकमच ॐ शिरसे स्वाहा ॐ मामूर्धानन्दिवो अर्धिं पृथिव्या वैश्वानरमृत आदातमग्निं कविकुं सम्राजमतिं जनानामासन्नापात्रं जनयन्त देवाः ॐ शिवाय ॐ मामर्माणिते वर्मणा चादयामि सोमस्वारागामृतेनानुहसाम गुरुर्वरेयो वर्णसे गृणोतु दयन्तं त्वां देवा वदन्तु ॐ कवचायम् ॐ मा विशतचतुर्दविशतो मुखो विशतो बाहुरुदविशतस्मात्रा सम्बाहुभ्यां नमति सम्पदत्रया भूमि जनयन् देव एकः ॐ मित्रयाय ॐ मानसो गेतनये मान आयुक्तिमानो गोकुमानो अस्ते पुरीरिका मानो वीरानुप्रभाविनो वगीर्यमिपन्तः सदनिपाहवामहे ॐ अस्त्राय ॐ ध्याये नित्यं महेशं प्रणतगिरिमां साधुचन्द्रावतं सं रत्नाकल्पोज्ज्वलाङ्गं परशुनिगवरामीतिहस्तं प्रसन्नं पद्मासीनं समन्तास्तुतमरगणैर्व्याघ्रकृतिवत्सानं विश्वाद्यं विश्ववन्द्यं निखिलवयहरं पञ्चवक्त्रं त्रिनेत्रं ॐ नमः पार्वतीपतये हर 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 महादेव शम्भो महे पशो मम आहमनानि हर्वदमात्मनासि हर्वदं गायत्री सुप्रगणस्तु पञ्चाशः बृहत्स्नेहाककुसोतिभिः सम्यन्तुपा श्रीपदाजा सगणपदाः विच्छन्दाजा सत्छन्दाः सुदेविः सम्यन्तुपा सहस्रोमाः सहछन्दस आवृतः सह प्रमालिकयः सतदैव्याः पूर्वेकं पन्थामनुदशरीरा अन्वाले विहेरख्यो नरस्मिन्
यजागतो दूरमुदैति दैवं तदु सुप्तशरदैवैति दूरङ्गमं ज्योतिकां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपतो मनीषिणोदिने कर्वन्ति किलते बुधीनाः तदपूर्वं दक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु बुधज्ञानमुतचेतो धृतिसज्ज्योतिरन्तरमृतं प्रदातु यस्मान्नरिते किङ्करकर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु भुवनं महिषपरिगृहीतममृतेन सर्वं जेन सायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् व्रतः सामजदो भक्ति यस्मिन् प्रतिष्ठिता रधना पारिवाराः तस्मिन् सत्त्वं सर्वमूलं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुकारति रस्वानि वज्रन्मनुत्यन्ने नीयते विशुद्धवादिन इव वृत्तरिसञ्जरति रञ्जरिसन्तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात्तः सभूमिको सर्वतस्पृत्पादरिशब्दसाङ्गुलं पुरुष एवेरको सर्वं च भूतं दशवाप्यम् उदाम्यतपथे सानो यदन्येनातिरोहति एतावान् च महिमातो जायां सपूरुषः पादौ चतुष्पा भूतानि त्रिपादशामृतं गिरि त्रिपादोर्व उदयपुरुषः पादौ सेवावः पुनः ततो विखण्डग्रामशासनान् समे अधि ततोऽपि राजजायत विराजो अधिपूरुषः तथातो अत्यरिष्यतपस्वान् भूमिमथो पुरः तस्माद्यज्ञा सर्वभूतः सान्द्रितं त्रिहराज्यं पशूंस्तां सक्रे वायुव्यानारण्या ग्राम्यास्तदे तस्माद्यज्ञा सर्वभूतरितः सामानि जनिरे छन्दागुंसिजनिरे तस्माद्यनुस्तस्माद्यजायत तस्मादस्मा अजायन्त केकेषु भयादतः रामो हदगिरे तस्मात् चाता अजावयः तं जनं बहिः प्रोक्षन् पुरुमञ्जातमग्रतः तेन देवा अयतन्त साध्यारिकयस्तदेश पुरुमं व्यददुः कतिनाप्य कल्पयन् मुखं किमस्यासीत् किं बाहु किमूरुपादा उचेत् ब्राह्मणोऽस्य मुखमासीत् बाहुराधन्यः कृतः ऊरुधरस्य तद्वैश्यः प्रजाशूद्रो अजायत मनसो जायत नाभ्या आसीदन्तरिक्षकं शिष्णोर्जौः समवर्तत पर्यां भूमिति सह श्रोत्रादसा लोकाहतभयन् विदुरुपेण हरिका देवाजन्यमतन्वत वसन्तोऽस्यासीदाज्यं रेम इमः शरद्धविः सतास्यासन् परिदयस्त्रिः सतसमिदः कृताः देवादतिज्ञन् कन्वाना अवग्नं पुरुषं पशुं जनेन जजमयगन्तदेवास्तानि धर्माणि प्रथमान्य संयास्तेनाकं वैनानः सतं तदुत्रपूर्वे साध्याः सन्धिदेवाः रसाच विश्वकर्मणः समवर्ततार्हे तस्य दुष्टाविदद्रूपमेति तन्मतस्य देवत्वमाजानवग्रे वेदाहनेतं पुरुषं महान्तमादित्यवर्णं तपसः परस्तात् तमेव विदित्वा मृत्युनेति नान्यः पन्था विद्यतेयनाय प्रजापरिसरनिगर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति वीरा तस्मिन् हतसुर्भुवनानि विश्व यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्राह्मण ब्राह्मण जनयन्तो देवा अदेवतभुवन्न यस्मै वं ब्राह्मणो विद्यासदेवा असन्वते श्रीसते लक्ष्मीस्तपज्ञा बहोरात्रे पार्श्वे नक्षत्रादिरूपमस्तिनो व्याप्तं विषण्णिकारा मुम्बैहार सर्वलोकं महिहार